माणूस प्रगत झाला असला तरी रूढी, समजुती आणि अंधश्रद्धा यांचा पगडा अजूनही समाजात दिसून येतो. या अंधश्रद्धांपायी कुटुंबातले ताणतणाव वाढतात, सुख नाहीसं होतं. माणसाला माणूस म्हणूनही लोक जगू देत नाहीत. अशाच एका कुटुंबाची ही कथा. लक्ष्मी ही विधवा तरुणी. विवाहानंतर महिन्याभरातच तिचा पती अपघातात मरण पावतो. या अपशकुनी सुनेमुळंच आपला मुलगा मरण पावला अशा विचारानं सासूच्या मनात ठाण मांडलेलं. घरातली इतर माणसं मात्र समंजस. पण सासूच्या आक्रस्ताळेपणापुढं कोणाचंच काही चालत नाही. शेवटी सगळ्यांच्या प्रयत्नामुळं, आग्रहामुळे आणि कणखरपणामुळं सासू नमते. तिला आपली चूक पटते. इतके दिवस साचलेल्या पाण्याचा निचरा होतो. निर्मळ प्रवाह सुरू होतो. घरातली सुखशांती परत येते. अशी ही कथा. रेखे मातः, अरे न कोऽपि प्रतिवचनं प्रयच्छति. कुत्र नु सर्वे गताः? रेखे! मन्ये गिरीशः आगतः. ओहो भ्रातः, त्वं किमिति पत्रं नालेखि? स्थानके एव ते स्वागतं व्याहृतं स्यात्. वराके, गृहं प्रवेष्टुमपि अवसरं देहि. अधुना ब्रूहि यद् अभिलषितं. त्वया पत्रं कस्मान्नालेखि? कस्मान्नालेखि? अये का त्वं प्रष्टुं? यद्यधिकं भाषसे कर्णौ ते उत्पाटयामि. आह, अरे मूढ, मोचय कर्णौ, मोचय नु. हाँ, एवं शरणं याचसे तर्हि मोचयामि. भवतु. सर्वेपि गृहजनाः क्व गताः? पिता तु शाकापणं गतः. शाकापणं स्वभावो दुरतिक्रमः. गोविंद जय जय गोपाल जय जय राधारमण हरि गोविंद गिरीश, जय जय सर्वमपि यथा पूर्वम् एव, गोपाल न किमपि विपरिवर्तितम्. माता देवपूजायां व्यग्रा दृश्यते. आम्, देवपूजां समाप्य मन्दिरं गमिष्यति. भ्रातृजाया न कुत्रापि दृश्यते. आर्या लक्ष्मीः तु प्रकोष्ठे स्थिता भवेत्. आकारयामि ताम्. आर्ये, आर्ये, पश्य पश्य, कः खलु आगतः? गिरीश, अधुना पर्याप्तः अवकाशः सम्पादितो नु? किमवकाशेन? इतः परम् अत्रैव चिरं स्थास्यामि. सेवायां स्थानान्तरणं मे संवृत्तम्. ओहो गिरीश, अपि कुशलं भवतः? कदा नु आगतोऽसि? नमस्ते आर्ये. अहं तु सर्वथा निरामयः. परं कियन्ते दुरवस्था. रेखे, किम् अस्यै उचितम् आहारमपि नाहरसि? इयं तु शुष्कं काष्ठदण्डमनुकरोति. ओह, नैवं मया प्रष्टव्यम्. आर्ये, सेवायां स्थानान्तरणेन इतः परम् अत्रैव स्थास्यामि. प्रियं मे संवृत्तम्. इदानीं स्वगृहे भुक्त्वा स्वस्थशरीरो भविष्यसि. अधुनापि दृढाङ्गोऽस्मि. पश्य पश्य, महाकायोऽस्मि. गिरीश, केवलं बुद्धिः ते ईषदिव वृद्धिं गता इति मन्ये. पुनरपि दुर्भाषणम्. वेणीं ते उत्पाटयामि. आह, अरे हताश, मुञ्च वेणीं. पश्य मातः, भ्राता मां ताडयति. यदि भ्राता ताडयति किं मया कर्तव्यम्? असमाप्य पूजां बहिर्नागच्छामि. अरे पुत्रक गिरीश, तात प्रणमामि. चिरञ्जीव, कदा खलु आगतः? आगच्छन्नेवास्मि. तात, सेवायां मे स्थानान्तरणं संवृत्तम्. इतः परम् अत्रैव स्थास्यामि. सत्यं? नूनम् ईश्वरः अस्मत्प्रार्थनां शृणोति. पुत्रक, शतधा विदीर्णं न हृदयं कैलासस्य मृत्युना. नेत्रयो तेजैव अपहृतम्. तव आगमनेन किमपि समाश्वासो लब्धः. तात, कः खलु ललाटलिखितं प्रमार्ष्टि.
भवानेव धीरतामपहाय दुःखाभिभूतः तिष्ठति कथमन्ये गृहजनाः। आम्, धैर्यं तु रक्षितव्यमेव। अये वधूः, लक्ष्मी, गिरीशाय कषायपेयमपि प्रयच्छ। आनयामि। रेखे, कथय मात्रे गिरीशः सम्प्राप्त इति, अन्यथा नैकान् होरान् पूजयिष्यति देवान्। तात देहि शाकफलानि महानसे स्थापयामि। पुत्रक गिरीश, शून्यमिदं गृहं मां भाययतीव। न जाने कस्य पापस्य फलानि भुञ्ज्महे, ननु मरणमेव शरणम्। किन्तु कुतो मन्दभाग्यानां मरणम्। माता ते अद्यापि वदति, कुलक्षणाया वधवाः प्रवेशमात्रेणैव युवा मे पुत्रकः। तात कथमत्र आर्याया दोषः। पुनरपि वध्वाः समर्थनं ननु पृच्छामि, यदि कृष्णमुखायास्तस्या दोषो नास्ति अथ कस्यायं दोषः। विवाहात् अनन्तरम् असमाप्ते एव मासे पुत्रकं मे भक्षितवती। अहो मूढता, यदि आर्या श्रोष्यति। नाहं बिभेमि। नेदं मया ज्ञातं यत् वधूरूपेण पिशाची गृहं प्रविशति इति। नाम्ना लक्ष्मीः, किन्तु गृहाण भ्रातः, आर्यया अपूपा वट्टिकाश्च कृताः, भक्षय तावत्। कषायपेयमपि आनय। आनयामि। तात इदं कषायपेयम्। हा हतास्मि। नीचे पुनरपि मत्पुरतः स्थितासि। ओहो, तूष्णीं तावदास्व। गिरीशः आगतः, त्वं तु। तर्हि किं वध्वा नीराजनं करोमि, जानन्त्यापि अस्या एवम् आचरणम्। शुभकार्ये अस्या छायापि दूरतः परिहरणीया इति सहस्रशः सकण्ठशोषं निवेदितम्। किन्तु कुलक्षणा इयं किमपि निमित्तम् उररीकृत्य पुरतो मे नृत्यतीव। हताशे, नीचे किं प्रस्तरवत् तिष्ठसि। पेयपात्राणि निधाय द्रुतमपसर। माता, ननु प्रमादो मे संवृत्तः, क्षम्यताम्। नैवं पुनः प्रमाद्यामि, एषा अपसरामि। गिरीश, पिब कषायपेयम्। तात तृप्तौ मे कर्णौ, नाहं पेयं पातुमिच्छामि। अहो वैपरीत्यम्। दृश्यताम्, मया उक्तम् अस्मै न रोचते। अहमेव दुर्भाषिणी संवृत्ता। सा किं मया दण्डेन पशुमारं हन्यते। हा दैवहतक, ननु छलितास्मि। हिंस्रया वध्वा पुत्रको मे खादितः। खादित्वापि सर्पिणीव कुण्डलं कृत्वा स्थितास्ति सर्वानपि गृहगतां दष्टुकामा। न वा मातृगृहं निवर्तते, न वा म्रियते। हतास्मि। हा कैलाश, पुत्रक, मुषितास्मि। अहो मोहमुपगता माता, भिषजन् तावदाकारयामि। मैवं पुत्रक, मैवम्। एवं प्रायो मोहस्तु त्रिचतुरेषु दिनेषु आवर्तते। उच्चैराक्रोशति, मनसा सन्त्रस्यति, मूर्छति, पुनरपि 5 निमिषेषु प्रकृतिम् आपद्यते। हे भगवन्, किमिति अद्यापि वृथा प्राणान् धारयामि। अकरुणः खलु ईश्वरः, किं मां जीवितेन आयासयति। अहो, आयुषामि बहु अपराधम्, चिरायुषाननु शापितास्मि। कृष्णमुखी, कुलक्षणा, पतिघातिनी अस्मि संवृत्ता। ललाट लिखितानि इमानि दूषणानि कथं वोढुमपि सहे। कियत् सहिष्ये यातनातापम्। प्रभो, देहि मे शक्तिं, यथा किल अग्निदिव्यानामपि नियन्त्रणं सोढास्मि। यथा वा ज्वालामुखानां तप्ते स्रोतसि पद्भ्यां प्रचलितुं प्रभविष्यामि, अथवा सोपालम्मानां प्रताडनानां हालाहलं प्रतिक्षणं पास्यामि। प्रभो, शरणागतास्मि, त्राहि मां, देहि शक्तिम्। आर्ये, अपि रोदिषि। न किल। आर्ये, जानामि ते दुःखम्,
तव दुःखेन दुःखितास्मि। अथापि आत्मानम् एव दोषभाजनं मन्त्रये। मैवं मैवं मनागपि चिन्तय मा च एतादृशं वोचः। अद्य अवश्यं वच्मि। भ्राता मे गिरीशः आगतः, तस्मै कथयामि त्वया सह मात्रा अनुष्ठीयमानान् क्रूरान् व्यवहारान्। नाहमितः परं तूष्णीं स्थातुं शक्नोमि। मैवं कृताः यदेव माता आचरति तत्खलु आर्ये, नूनं तां मातृपदेन सम्बोद्धुमपि अपत्रपे। मनुष्येन सह पशुवत् व्यवहरन्त्यास्तस्या दुहितास्मि इति विचिन्त्यैव लज्जाभिभूतास्मि ननु। किमत्र करोमि? रेखे रेखे, पुनरपि तया कृष्णमुख्या सङ्गतासि? अत्र आगत्य स्वाध्यायं पठ। प्रियाञ्च ते आर्यां पृच्छ, भाण्डमार्जनं किं ते पिता करिष्यति? अहमेव मार्जयामि मातः, मा कुप्य। चिन्तितमासीत् किञ्चित् कालं विश्रमिष्ये इति, किन्तु कुतो मे विश्रामः। मातः, आर्या ज्वरेण पीडितास्ति। तर्हि मया किं कार्यम्? अथ कोऽन्यः करिष्यति? तस्याः सेवार्थं त्वं नु आगतः। तथ्यमुक्तं त्वया। त्वं हि तया भोजनं पाचयसि, भाण्डानि मार्जयसि, वस्त्राणि निर्णेजयसि, गृहाङ्गणं सम्मार्जयसि, स्वौ चरणौ संवाहयसि। तदर्थं मुष्टिमितम् अन्नं प्रदाय तस्याः बहु उपकरोषि किल? किं तर्हि प्रतिदिनं तस्याः पूजां विदधामि? गृहेऽस्मिन् प्रथमं पदं न्यस्यन्त्या एव तया कुलक्षणया। मातः, पुनरपि वार्तामिमां मत्पुरतः क्रियमाणां नेच्छामि। अत्र आर्यायाः को दोषः? किं तया कैलाशः मृत्युवशन्नीतः? नक्तं दिवं क्वचनैः सन्तर्ज्य कां किल दुर्दशामापादिता सा त्वया? अद्य प्रभृति भाण्डमार्जनार्थं दासी नियोज्यताम्। न किल आर्यया एतानि कष्टसाध्यानि कार्याणि कारयितव्यानि? मैवं कृताः अहं गृहवधूः अस्मि। दैवहतापि मन्दभागापि अस्य गृहस्य वधूः अस्मि। गृहकर्मणां निर्वाहः मे स्वधर्मः। धर्माधर्मयोः गूढं तत्त्वं न जानामि, न च वाचा प्रतिवदितुं शक्नोमि। एहि, रुग्णालयं गच्छावः। औषधं सेवनीयमेव। पुत्री, अपि स्वस्थासि? आम्, स्वस्थशरीरास्मि। शुभान्ते वार्तान् निवेदये। अद्य किल विक्रयभृतिः लब्धा। तदर्थं वर्षद्वयं प्रयतितं। यदद्य कैलासः अजीविष्यत् प्रसन्नः अभविष्यत्। तस्य मनोरथः किल दैवेन पूरितः। मन्दभाग्याहं शुभेऽस्मिन् कार्ये विघ्नभूता नाभूवम् इत्येव मे सन्तोषस्थानम्। पितः, अहमपि प्रमुदिता अस्मि अनया वार्तया। चरणयोस्ते रजः शिरसि धृत्वा प्रणमामि। तावता भाले मे श्लिष्टः दौर्भाग्यकलङ्कः धूसरो भवतु। प्रणमामि पितः, प्रणमामि। पुत्री, कया वा आशिषा त्वां संयोजयामि। ननु भ्रान्तोऽस्मि। यदि भणामि पुत्री, चिरायुषी भूयाः। अभिशाप एव भवेत्, न आशीः। पितः, तं किलमाशिषं देहि येन अस्मात् अभिशप्तात् अवाञ्छितात् जीवितात् सद्यो मुक्तिं लभेय। मृत्योर्वरं देहि पिता, मृत्योर्वरं देहि। मृत्योर्वरं निहसे पुत्री। अनेन नूनं त्वया अस्मत् मुखभङ्गः कृतः। पुत्री, सत्यं त्वं किल अस्माभिः नरकयातनाभिः पीडिता। श्वश्रूस्ते अल्पज्ञा मूढप्राया इति अवगत्य क्षमां विधातुम् अर्हसि।
अहमेव मूढा प्रेषयत मां मनोरुग्णालयम् एतदेव सर्वे इच्छन्ति नु। मातः अस्मद्वचनमपि श्रूयताम्। तव पिता मां मूढां मन्यते, पुत्री मां प्रस्तरं ब्रवीति, अथापि श्रोतव्यम् अवशिष्यते। मातः विचारय ननु, किम् आर्या बहिः गन्तुमपि नेच्छेत्, न वा भ्रमितुं वाञ्छेत्? किन्तु सा गृहेऽस्मिन् बन्दिगृहं गृहीता। यदि रेखया सह चित्रपटं द्रष्टुं गच्छेत्, प्रातिवेशिकाः थूत्कृत्य उपहसिष्यन्ति। प्रातिवेशिकानां सन्तोषाय किं गृहजनानां कण्ठग्रहः युक्तः? युक्ततरः इति ब्रवीमि। कर्मणः फलं किल भोक्तव्यम्। भ्रमणं, हासः, सम्भाषणम् इत्येवं प्रायः तस्याः ललाटलेखो नास्ति। कथम् अन्यथा तया विधवया भाव्यम्? त्वया सह भाषणमपि कण्ठशोषः। अधुना तस्यै विषन्देहि, दुःखात् मुक्तिमपि लभेत सा। ननु मामेव मारयत, अहमेव कण्टकवत् सर्वान् तुदामि। आगतमात्रया एव ते मात्रा उच्चैर्वादः प्रारब्धः। यथा पश्यामि सर्वथा अस्याः कण्ठशोष एव प्रवर्तते। भवतु, अधुना अन्यां शुभां वार्तां शृणुथ। श्यामायाः सकाशात् तन्त्री सन्देशः लब्धः। सा हि पुत्ररत्नं प्रासोष्ट। प्रभो धन्योऽसि, वर्धामहे अनया वार्तया। फले ग्रहिर्मे प्रार्थना, पुत्री मे पुत्रं प्रसूतवती। दुहितुर्मे पुत्रलाभ हेतोः अभिनन्दनपरां तन्त्रीं प्रेषयत। प्रेषयामि। प्रथमः मे दौहित्रः अजायत इति दुग्धमोदकाः प्रदातव्याः। हा दैवहतक, अद्य कैलासः नास्ति, तं वधूः खादितवती। अद्यत्वेऽपि तूष्णीमास्व। पुत्रीवधोः नास्ति किल विशेषः इति अवगच्छतु। अपि अवगतं मातः। अहं मूढा इति समेषाम् आकूतम्, किन्तु पश्यत, श्वो भूते पूजा भवेत्, तदा कुलक्षणं तुण्डं न दर्शनीयम् इति वधूः ज्ञापयितव्या, अन्यथा तां गृहान् निष्कासयामि। कां निष्कासयसि मातः? का त्वं मां प्रति प्रष्टुम्? रेखे, प्रियन्ते निवेदनीयम्, श्यामायां पुत्रः अजनी। श्यामायाः पुत्रः? हन्तमातर्जीवामि। अहमधुना मातृश्वसा, आर्या च मामी संवृत्ता। तर्हि त्वरये आर्यां निवेदयितुम्। श्यामायां पुत्रः अजनी इति मा तस्मै निवेदय। राक्षस्याः दृष्टिरपि परिहर्तव्या। मातः, किमेवं प्रायं सर्वदैव वदसि? तस्मिन् दिने आर्या अलक्तकेन पाणितलं रञ्जयन्ती आसीत्। तदा अपि त्वया उक्तम्, कृष्णमुख्या वध्वा यदि अलक्तकं रञ्जयसि ताडयित्वा त्वचमुत्पाटयामि इति। वराकी सा अश्रूणि पीत्वा अधोमुखी प्रकोष्ठं प्रविष्टा। तदैव मया तिक्तम् उत्तरं प्रदत्तं चेत् स्यात्। तर्हि कर्णयोः धृत्वा तवापि बहिर्निष्कासनं स्थितमेव। मातः, अधिकमाकर्षणे धनुर्गुणोऽपि नूनं त्रुट्यति। मा पराधिकार चर्चां कुरु, मा च माम् उपदिश। कर्णौ उद्घाट्य शृणु, गृहेऽस्मिन् यत् अहं वच्मि तदेव भविष्यति। श्रुतम्? मन्ये वरयात्रा प्रवर्तते। पश्यामि नु। अहो अश्वारूढो वरः, कृशेन शरीरेण सुदाम्ना स्पर्धते, अथ मल्लस्य गर्वं वहति। आर्ये, एहि गवाक्षं, पश्य शोभायात्राम्। दृष्ट्वापि किमहं मन्दभागिनी करोमि, त्वमेव पश्य। मत्प्राणैः शापितासि यदि न पश्यसि। मैवं वोचः, दैवहतया मया न इदं शुभकार्यं द्रष्टव्यमपि। आर्ये, एवमस्ति रेखे, एवमस्ति। विधवाहमस्मि, ननु दुष्टा मे दृष्टिः। अपि च किं मया द्रष्टव्यं? यो हि मया स्निग्धयापि दृष्ट्या दृष्टः, सोऽपि रुष्टो भूत्वा मामेकाकिनीं त्यक्त्वा असन्निवृत्तयात्।
अत्यन्तं गतः। किमहं करोमि, किं करोमि? आर्ये ननु स्थिरा भव। रेखे, अद्यापि स्मरामि। वरवेषेण शोभितः तव भ्राता मया सस्पृहन् दृष्टः आसीत्। कुन्दमुकुलानां मालाभिः परिवृतः तस्य मुखचन्द्रमाः मां ननु अमोहयत्। सख्यस्तु माम् ऊचुः, ईदृशः शोभनो वरः नाम पूर्वजन्मनः पुण्यस्य फलम्। भाग्ये मे ममैव असूया अजनि। मन्ये ममैव कुदृष्ट्या सप्रतिहतः। मन्दभागिनी अहं तमेव राक्षसीव भक्षितवती। हा, हतास्मि। आर्ये आर्ये इदम् औषधम्। वैद्यः अवादीत् मासमेकं सपथ्यम् औषधं सेवितव्यम्। ओहो, नाहं रुग्णा। किमर्थमिदम् औषधम्? यदि रुग्णा नासी शक्तिसंग्रहार्थं सेवस्व। न चाहं शक्तिहीना। आर्ये प्रायस्त्वया मासान् यावत् दर्पणो न दृष्टः। कस्यार्थे दर्पणो द्रष्टव्यः? त्वदर्थे द्रष्टव्यः। सुखेन किल जीवितव्यम्। प्रतिदिनं शरीरेण कृशा भवसि। किं करोमि? इयमेव नियतिर्ननु। नियतिमपि अन्यथा करिष्यामः। जीवनं हि मरुभूमिः इति पूर्वं त्वया उदाहृतम्। किन्तु मरुभूमिः अपि क्वचित् स्निग्धच्छायां लभते। शृणु सावधानं यत् अहं ब्रवीमि। माम् अन्यथा सम्भावय। निर्णये तु त्वमेव प्रमाणम्। पुत्री, शृणु सावधानं यदहं ब्रवीमि। माम् अन्यथा संभावय। निर्णये तु त्वमेवाधिकृतासि। अवगतम्? अवगतम्। पुत्रेण सह श्यामा हि आगमिष्यति। कानिचित् दिनानि त्वया मातृगृहं गन्तव्यम् इति श्वश्रूस्ते इच्छति। येन मे कृष्णा छाया श्यामायां तत्पुत्रे च मा पततु इति। श्वश्रूस्ते जीर्णशीर्णान् आचारान् अद्यापि परिपालयति। अंधश्रद्धाभिः आविष्टा अस्ति। किं करोमि? तात, मम छाययापि श्यामायाः तत्पुत्रस्य च अशुभं सम्पद्येत इति त्वमपि अवगच्छसि ननु? न, नाहमेवं मन्ये। तर्हि इहैव मां स्थातुमानुजानीहि तात। तात, शपथं करोमि, यावत् श्यामा अत्र वसति तावत् मम प्रकोष्ठे एव बन्धनस्था इव स्थास्यामि। मम मुखमपि न दर्शयामि। किन्तु पुत्री, तात, मयि दयां कुरु, भिक्षां याचे। गृहेऽस्मिन् शिबिकाम् आरुह्य प्रविष्टा, प्रेतासनमारुह्य एव गृहात् अस्मात् निर्गच्छामि। पुत्री, त्वया हि अलोकसाधारणं तत्त्वं श्रावितं। न किल तव दुःखं न जानीमः। रात्रौ निद्रामपि न लभे। दूरतः ममैव पुत्री मां करुणमाकारयति इति प्रतिभासते। कथं दर्शयामि तव दुःखेन शतधा विदीर्णं मे हृदयम्। मृतः पुत्रस्तु न पुनरागच्छेत्। या तु जीवति तामपि न रक्षामः। मन्दभाग्योऽस्मि पुत्री, मन्दभाग्योऽस्मि। पुत्री, तव आकुतं शिरसा ध्रियते। त्वम् इतो न गमिष्यसि। श्यामा आगच्छतु न वा आगच्छतु, त्वम् इतो न गमिष्यसि। ओहो, दुहिता मे आगता। ओहो, दर्शनीयो दौहित्रः। ननु नेत्रे निर्वापयति। कस्यापि दुष्टा दृष्टिः मास्मिन् पततु। मातः, पुत्रो मे तस्य पितुः अनुकरोति ननु। अले पुत्तक, ममान्तिकं नागच्छसि। अद्यापि निद्रात्येव मुग्धः। श्यामे, अपि कुशलिनः सर्वे श्वशुरगृहे? ननु कुशलिनः। गिरीशः कुत्र गतः? प्रकोष्ठे स्यात्। अथ आर्या मातृगृहं गता। यदि मातृगृहं गच्छेत् किमर्थं रोदितव्यम् अस्माभिः? राक्षसी सा इतः निष्क्रमणस्य वार्तामपि न करोति। मातः, सा आर्या राक्षसी? किं तर्हि कुलदेवता अस्ति? प्रविष्टमात्रे एव तया? तर्हि अहमपि राक्षसी भवामि। विवाहात् समनन्तरमेव 50,000 पणानां राशेः क्षयः,
व्यवहारे श्वशुरेण मे अनुभूतः मम पदन्यासेन एव धनक्षयः इति श्वशुरौ मां दूषयिष्यतः इति चिन्तयैव शरीरे वेपतुः समजनि किन्तु तौ उचतुः व्यवहारे वृद्धिक्षयौ स्थितावेव नात्र चिन्ताकार्या कुरु विशालं मनः त्वं हि नः गृहस्य लक्ष्मीः गृहाङ्गणस्य शोभा असि। पुत्री, मयापि माता ते इत्थमेव अवगतार्था कृता, किन्तु न सा अवगच्छति। ननु हृदयं मे पृच्छ कथं तत् समाहितं स्यात्। राक्षसी सा युवानं मे पुत्रं भक्षितवती। अत्र आर्यायाः को दोषः? यदि तस्याः स्थाने अहम् अभूवम्, यदि विपत्ति इयं मया अनुभाव्या, यदि च श्वशुरौ मां तर्जयतः कियत् ते दुःखं स्यान्ननु। मातः भवितव्यता ननु ईदृशी आसीत्। मातः विस्मर, अधुना सर्वं दुःखं विस्मर। कथं विस्मरामि? एतत्तु त्वया विस्मृतं यत् प्रवर्षति देवे दुर्दिने तस्मिन् वात्यायाम् आपणेषु कैलासः त्वया प्रहितः न आर्यया। यदि स निर्बन्धं त्वया न प्रेषितः अभविष्यत् भ्राता मे कैलासः अद्य अजीविष्यत्। तस्य मृत्योः त्वमेव खलु कारणं, त्वमेव कारणं। रेखे, मा एनां प्रतिबध्निः। वदतु, यथा कामं वदतु। एतदेव श्रोतुं कर्णौ मे स्पृहयतः, किन्तु न कोऽपि माम् अदूषयत्। मम मनः एव मां किमपि दूषयति स्म। अथापि मम अपराधं वध्वां सङ्क्रामितुम् ऐच्छम्। मयि एव सन्तप्ताहं वधूं क्रोधविषयम् अकार्षम्। रेखया यथार्थमुक्तम्। भवन्तोऽपि वदन्तु। आकारय गिरीशं, ब्रूहि च वधूम्। अहमेव पुत्रस्य हनित्री, अहमेव घातयित्री। जीवनं मरणं च उभावपि विधात्रैव विहिते। एतावन्तेव दिनानि कैलासस्य अस्माकं च मिलनं नियत्या निर्धारितम्। किमत्र प्रवर्तते? श्यामे, त्वं कुशलिनी ननु? अथ किं? किन्तु आर्यालक्ष्मीः क्वास्ति? स्वीये प्रकोष्ठे। तस्याः छाया त्वया परिहर्तव्या इति माता मन्यते। मातः, कथं तव मुखात् इयं क्रूरा वाक् निस्सरति? अहमेव तस्याः प्रकोष्ठं गच्छामि। तिष्ठ, अहमेव तामत्र आह्वयामि। लक्ष्मी, इत एहि। श्यामे, तव पत्रं मया लब्धम्। तदनुसृत्य बहुविचार्य च मया निर्णयः कृतः। तात मया लक्ष्म्याः पाणिग्रहः कर्तव्यः इति निर्णयः कृतः। गिरीश, पुत्र, अभिनन्दामि ते निर्णयम्। मयापि एवमेव चिन्तितम्, किन्तु अपवादभीत्या मुखात् न निःसृतम्। त्वया किल अस्यन्दमानाः स्थावरा दुरभिगन्धा आपः विमोचिताः। अधुना गृहेऽस्मिन् निर्मलः सुन्दरश्च जीवनौघः प्रवहतात् इति आशासे।